नमस्कारः। भवतां समेषां सुस्वागतम् अद्यतनीय कक्षायां मया अत्र विधीयते। एतत्तु सर्वविदितमेव अस्ति, ज्योतिषगणितस्य एषा कक्षा प्रचलति इदानीं। 14 पत्रमिदं सिद्धान्ततत्त्वविवेकग्रन्थस्य अद्यतनीय कक्षायाः यः खलु विषयः वर्तते। तृतीयोऽयं पाठः, यस्य विषयः विविधमतानां खण्डनम्। अत्र अस्य विषयस्य किं स्वरूपमस्ति, किं वा उद्देश्यमस्ति, विविधमतानि च कानि सन्ति, तेषां मतानां खण्डनं केन कृतं, कस्य खण्डनं कृतं, किमर्थं कृतं, उचितं कृतं, अनुचितं वा कृतं, दुराग्रबुद्धिया कृतं, एतत् सर्वमपि वयं सर्वे अस्मिन् पाठे चर्चयिष्यामः। विषयम् अधिकृत्य विविधमतानां खण्डनं विषयेऽस्मिन् पूर्वमेव मया किञ्चित् उपस्थाप्यते। पाठेऽस्मिन् अयि भो छात्राः, वयम् अत्र अस्माकं ज्योतिषशास्त्रीय या परम्परा वर्तते, तस्याः परम्परायाः मुख्यत्वेन विभागत्रयं वयं कर्तुं शक्नुमः। सौरपरम्परा, आर्यपरम्परा, ब्राह्मपरम्परा। सौरमतेन या परम्परा प्रचलिता, येन च सा परम्परा अधीता, सा परम्परा सौरमताभिप्रायिका परम्परा। आर्यसम्बन्धी या परम्परा, आर्य सिद्धांत संबंधी या परंपरा, सा आर्य परंपरा। ब्राह्म संबंधी या परंपरा, सा ब्राह्म परंपरा वर्तते। अस्माकं सौर परंपरायां यद् मतं सौरमते प्रतिपादितं विद्यते, तेषां मतानां खण्डनं कृतं ब्राह्ममताभिप्रायिक। अस्माकं भास्कराचार्येण ब्राह्ममत स्वीकृत्य स्वकीय परंपरा अग्रे निस्सारिता। तैः सौरमत स्थापनं, सौरमतस्य या परंपरा प्रचलिता, तत्र कमलाकर भट्ट इत्यनेन भास्कराचार्य महोदयानां खण्डनं स्वकीय ग्रंथे कमलाकर भट्टेन सिद्धांत तत्त्वविवेके कृतं विद्यते। तेषामेव मतानां, अर्थात भास्कराचार्यस्य मतानां कमलाकरेण खण्डनं कृतं, तेषामेव मतानां खण्डनानां च अत्र पाठेऽस्मिन् विवरणं कृतं विद्यते। अयि भो छात्राः, तैः केषां मतानां खण्डनं कृतं, खण्डनं यत् कृतं तत् समीक्षारूपेण कृता, समीक्षारूपेण खण्डना कृता वा दुराग्रबुद्धिया कृता, इत्येतत् सर्वमपि वयमत्र चर्चयिष्यामः। अयि भो छात्राः, भवन्तः सर्वे जानन्ति, भवतां मनसि इदानीं नैसर्गिकी जिज्ञासा जायते यत् किमर्थम् अस्य पाठस्य अध्ययनं स्यात्, किमर्थम् एतेषां मतानां खण्डनम् अस्माभिः श्रूयते, अधीयते च। अतः अस्य पाठस्य यानि उद्देश्यानि सन्ति, येषाम् उद्देश्यानां प्रयोजनं मनसि निधायैव आचार्यैः अस्य पाठस्य संरचना कृता। अतो अस्मात् कारणात् अस्य पाठस्य यानि उद्देश्यानि सन्ति, तेषाम् उपस्थापनम् इदानीं मया भवतां पुरतः क्रियते। सर्वप्रथमं लम्बनविषये पूर्वाचार्याणां मतानि सारल्येन ज्ञास्यन्ते। तैः किमुक्तं, तत्र लम्बनविषये तैः यत्किमपि उक्तं तत् सर्वमपि पाठेऽस्मिन् वयं चर्चयिष्यामः। तेषां किं मतमासीत्, कथं किं भवति लम्बनं, कुत्र तस्य प्रयोजनं भवति, किं तस्य स्वरूपं किं भवति, प्रयोजनमपि उपयोगिता च, इत्येतत् सर्वमपि वयम् अत्र पाठेऽस्मिन् चर्चयिष्यामः। अयि भो छात्राः, लम्बनस्य प्रयोजनं तु सूर्यग्रहणे एव भवति। सूर्यग्रहणगणिते तस्य प्रयोगश्च कथं क्रियते, कथं तस्य आनयनं क्रियते, इत्येतदपि सर्वम् अस्मिन् पाठे वयं चर्चयिष्यामः। सहैव
सूर्यग्रहणे लंबन विषये वास्तविक स्वरूपं किं भवति, लंबनस्य यत् स्वरूपं भवति तदत्र पाठेऽस्मिन् वयं चर्चयिष्यामः। अयि भो छात्राः, पूर्वं तु अत्र वृत्तचित्रमाध्यमेन अस्माभिः प्रदर्श्यते यत् लंबन मतखण्डनं कथं कृतं, तद् भास्कराचार्य मतं, मुनीश्वर मतं, मुनीश्वरोपि सौरमतस्यापि अनुयायी, सौरमतस्यैव अनुयायिनः आसन्। एतेपि भास्कराचार्यस्य मतं तत्र लंबनमेव, मुनीश्वर मतेन गर्भक्षितिजस्थ लंबनमिति। अनेन वृत्तचित्र माध्यमेन अस्माभिः ज्ञातं यत् भास्कराचार्येण स्वकीय लंबन विषये मतमिदं स्थापितं, मुनीश्वराचार्येण च गर्भक्षितिजस्थ लंबनमिति प्रतिपादितं विद्यते। एवमेव वृत्तचित्र माध्यमेन भास्कर मुनीश्वराद्याचार्याणां प्रतिपादित लंबन स्वरूपे तथा च तस्य आनयने यद् वास्तविकं गोलरीत्या स्थौल्यं आर्ष विरोधित्वं कमलाकरेण अवगमितं, तस्य प्रतिपादनं तेषां मतानां खण्डनरूपेण सिद्धांत तत्वविवेककारेण तत्र समुपस्थापितम्। अत्र सर्वप्रथमं भास्करोपर्यापेक्षेपपूर्वकं प्राचीन मतानुसारी लंबनं कथयिष्यते। तद्यथा भास्करोपरि साक्षेपमाह तत्र श्री भास्कराचार्य वरैर्बुधेन्द्र शिरोमणित्वेन महत्प्रसिद्धैः यच्छास्त्रबद्धा नयनानुसारं विलंबनं स्वीयकृतौ कृतं तैः यथार्थ वस्तु ग्रहणा समर्थैर्याचेरिता लंबन कल्पनाद्यैः सात्वत्र लोक व्यवहार सिद्ध्यै गेया यथार्थानुभवे न योग्या। अयि भो छात्राः, अस्य श्लोकस्य अर्थः वर्तते श्री भास्कराचार्यवरैः श्रेष्ठैः बुधेन्द्रैः विद्वांसः सिद्धांत शिरोमणित्वेन सिद्धांत शिरोमणि ग्रंथस्य रचनया महत्प्रसिद्धैः तैः तत्र शास्त्रबद्धा नयनानुसारं यद् विलंबनं स्वीयकृतौ निजरचित ग्रंथे तैः कृतं तद् यथार्थ वस्तु ग्रहणा समर्थैः नाम वास्तविक लंबन स्वरूपानयन प्राप्तौ असमर्थैः। अत्र याच लंबन कल्पना आद्यैः पूर्वाचार्यैः ईरिता कथिता सा तु लोक व्यवहार सिद्ध्यै गेया, परं यथार्थानुभवे लंबनस्य गोलरीत्या वास्तविक स्वरूपावगमे न योग्या इति। तत्र प्राचीन मतानुसारमेव परलंबानयनमाह। तत्र गत्यन्तरस्य तिथ्यंशः परलंबनलिप्तिकाः गति योजनतिथ्यंशः कुदलस्य यतो मितिः परलंबनलिप्ताग्नि त्रिज्याप्ता रविदृग्जका दिगलंबनकलास्ताः सुरेव दृक्षेपतो नतिः। यतो हि गत्यन्तरस्य तिथ्यंश 15 अंशाः परलंबनलिप्तिकाः परमलंबनकलाः भवन्ति। अतः गतियोजनतिथ्यंशः योजनात्मिका गतेः 15 अंशाः कूदलस्य अर्थात् भूव्यासार्धस्य मिति प्रमाणं भवति। अथ रविदृग्जका, तत्र रविदृग्जका रवेः दृग्ज्या अर्थात् परलंबनलिप्ताग्नि परमलंबनकलया निघ्ना गुण्या त्रिज्याप्ता त्रिज्या भक्त्या ताः दिगलंबनकलाः स्युः। एवं दृक्षेपतो नतिः स्यात्। अत्र का उपपत्तिः वर्तते, किं वा उद्देश्यं वर्तते, उपपत्ति चित्रमाध्यमेन प्रदर्श्यते। तत्र र ज इति रविकक्षा स्पष्ट, अ च इति चंद्रकक्षा, प्रि इति पृष्ठस्थानं, के इति भूकेन्द्रं, र इति रवि, चंग इति चंद्रः। तत्र के अ के च इति चंद्रकर्णः, के र के त के ज इति रविकर्णः, प्रि अ र तथा प्रि च त इति पृष्ठसूत्रं वर्तते। के प्रि ख
इति स्वखमध्यगत ऊर्ध्वाधर सूत्रं वर्तते। अतः पू प्री र इति पृष्ठ सूत्र छन्न चंद्र कक्षायाम अबिंदौ पृष्ठीय ग्रहः, के र गर्भ सूत्र छिन्न चंद्र कक्षायाम चम बिंदौ गर्भीय ग्रहः, तेन अच इति दिगलंबनम कोण अके च इति। कोण अके च तुल्य कोण प्री अके ऋणम कोण प्री र के इति। अनयोर अंतरमेव कोण अके च भवति। अतः प्री अके इति त्रिभुजे ज्या कोण प्री अके अस्य मानं भवति प्री के गुणित ज्या कोण के प्री अ इति गुणनफलं के अ इत्यनेन विभज्य, अथवा ज्या चन रि द्रि ल इति मानं भवति भूव्यासार्ध गुणित ज्या प्री न अनयोर गुणनफलं चंक इत्यनेन विभज्य मानं प्राप्यते। एवमेव तत्र ज्या भवति ज्या प्री न गुणित ज्या प ल अनयोर गुणनफलं त्रिज्या विभक्ते सति मानं प्राप्यते। एवं ज्या र द्रि ल अस्य मानं भवति ज्या कोण के प्री र गुणित के प्री अनयोर गुणनफलं र के इत्यनेन विभज्य मानं प्राप्यते। तत्र ज्या र प्री न भूव्यासार्धेन गुणनं कृत्वा गुणनफलं र क इत्यनेन विभज्य मानं भवति। तत्र ज्या र प्री न गुणित ज्या र प ल अनयोर गुणनफलं त्रिज्या विभक्ते सति अनेन परमलंबन लिप्ताग्नीति श्लोक उपपद्यते। अत्र यदि ज्या र प्री न अस्य मानं त्रिज्या तदा र रवि त बिंदौ भविष्यति। तदा ज्या कोण के त प्री इत्यस्य मानं के प्री गुणित त्रिज्या अनयोर गुणनफलं के त इत्यनेन विभज्य ज्या कोण के त प्री इत्यस्य मानं भूव्यासार्ध गुणित त्रिज्या गुणनफलं च र क इत्यनेन विभज्य मानं प्राप्यते। इयं ज्यात्मिका योजनात्मिका तु र क यो इत्यस्य गुणनं ज्या प ल अनयोर गुणनफलं त्रिज्या विभक्ते सति तदत्र तत्र भूव्यासार्धमानं भवति ग अ अस्य पंचदशभिर्विभज्य इति सर्वम् उपपन्नमेवास्ति। तत्र मुनीश्वरेण किं प्रतिपादितम् अस्मिन् विषये तदत्र इदानीं मया उपस्थाप्यते। केचित्तु सूर्यश्रवणे भुजेतु कोटिस्तु भुव्यासदलं च कर्णः तद्वर्ग योगस्य पदं कुपृष्ठा द्रव्यंतरे क्षेत्रमिदं तथान्यत्। इंद्वर्क कर्णांतरगो भुजोर्का तदग्रतः पृष्ठज सूत्र मध्ये कोटि स्वरूपा परलंबनस्य ज्यायोजनैः स्वश्रवणांतरे स्यात् तज्ञानमाद्योक्त भुजाच्च कोटे त्रैराशिका ज्ञात तदन्य कोटौ स्यात् तज्जकायाश्चकलीकृतायाश्चापं च गर्भ क्षिजिजस्तथर्सितेर्के परम स्वदृक् लंबनमित्थमाहुस्तन्नैव युक्तं विहितं नितान्तम् अदर्शनादत्र रवेस्तदुत्थ दृग्लंबनक्षेप संयुक्त सिद्धे। अयि भो छात्राः मित्राणि च अस्मिन् श्लोके केचित्तु मुनीश्वराचार्यैस्तु भुजेतु सूर्यश्रवणे रविकरणे भूव्यासार्धदलम् अर्थात अर्धं तु कोटिः तदवर्ग योगस्य भुजकोटिवर्गस्य पदं मूलं कुपृष्ठाद् रव्यन्तरे भूपृष्ठाद् रविकेन्द्रान्तरे अन्तराले च कर्णः। इदं क्षेत्रं तथान्यद् द्वितीयम् इंद्वर्क कर्णांतरगो रविचंद्र कर्णांतरगतो भुजो पृष्ठज सूत्र मध्ये पृष्ठ क्षितिज मध्ये अर्थात तत्र अर्कात् अग्रतः स्वश्रवणांतरे स्वकर्णांतरे नाम तत्र कोटि स्वरूपा परलंबनस्य परमलंबनस्य या ज्या योजनैः स्यात्। तज्ज्ञानं तद कोटेः ज्ञानं त्रैराशिकात्
आद्योक्त प्रथमोक्त तत्र क्षेत्रस्य कोटेः भुजात् च तदन्यकोटौ ज्ञातः स्यात्। कलीकृतायाः तज्जकायाश्च चापं गर्भक्षितिजस्थिते अर्के सति इत्थं स्वदृगलम्बन परं परमम् आहुः तन्नैव युक्तं विहितम्। अत्र तदुत्थ दृगलम्बन क्षेत्र संयुक्तिः रवेः नितान्तम् अदर्शनात् असिद्धेः इति। अत्र का उपपत्तिः वर्तते तदत्र चित्रमाध्यमेन प्रदर्श्यते। अथ रप्रीके प्रदर्शितेऽस्मिन् चित्रे त्रिभुजे वर्तते। रके इति रविकर्णः भुजः वा, के प्री इति भूव्यासार्धं कोटिः वा। रके अनयोर्वर्गः धन के प्री अनयोर्वर्गः द्वयोर्योगे कृते सति तयोर्वर्गमूलः कृते सति रप्री इति लभ्यते। इत्येवं रकर्ण तस्य वर्गः भूव्यासार्धस्य वर्गः अनयोर्योगः तयोर्योगे कृते सति तयोर्वर्गमूलः कृते सति प्रीकर्णः इति प्राप्यते। इत्येकं त्रिभुजं भवति। तथा र ल च इति त्रिभुजे र ल इत्यस्य मानं के ल ऋण र ल र के इति भवति। अर्थात् र फ ऋण च क इति र ल वा भुजः भवति। र के रेखायां ल बिन्दौ लम्बस्वरूपिणौ ल च रेखां कोटिः र च कर्णः अत्र। तदा र ल गुणित के प्री अनयोर्गुणनफलं र के इत्यनेन विभज्य अस्माभिः लभ्यते ल च। अयि भो छात्राः, अस्याश्चापं ल त मितं परमं दृगलम्बनम् आहुः। तत्रादौ ल त चापस्य ल च रेखा स्पर्शरेखा खण्डरूपिणौ स्यात्। तथा च ल त चापस्य ज्यातौ अल्पा चास्ति। तदा कथं तां ज्यां प्रकल्प्य चापे कृते ल त चापं भविष्यति। अस्तु, तावत् स एव भ्रमः। गर्भक्षितिजे भूपृष्ठस्थो द्रष्टुः रविर्दर्शनमेव न भवति। एतावता तेन तदुक्तं सर्वथा युक्तिविरुद्धमेवास्ति। तत्र एतद् खण्डन हेतु अत्र उपस्थाप्यते। यतो भूमिपृष्ठाश्च तद्भेदतो यद् रवे सम्मुखं दृग्भवं तत्र सूत्रम् असत्स्वीकृता वाप्ययुतान्यकोटिर्नसालम्बनज्यकात्वेन सिद्धा। अस्य श्लोकस्य अर्थः वर्तते यतो भूमिपृष्ठात् तद् भूमिं भेदतो भित्त्वा यद्रवेः सम्मुखं सूत्रं तन्न दृग्भवं नाम दृक्सूत्रम् असत्स्वीकृतौ अपि स अन्यकोटिः अयुक्तः स्यात्। लम्बनस्य ज्याकत्वेन लम्बनचापस्य ज्यारूपेण सिद्धा न भवति। अस्य का उपपत्तिः वर्तते? तत्र अस्मात् कारणात् प्री इति भूपृष्ठबिन्दुतः तद् भूपृष्ठस्य क बिन्दौ छेदतो गर्भक्षितिजस्थ र बिन्दुस्थं रवेः सम्मुखं यद् प्री र सूत्रं तददृग्भवं सूत्रम् अर्थात् दृष्टिसूत्रं न स्यात्। यतः र प्री सूत्रं भूबिम्बं छित्त्वा वर्तते। न हि प्रीबिन्दौ भूपृष्ठस्थ द्रष्टुः गर्भक्षितिजस्थ रवेः दर्शनं संभवति भूपृष्ठा विरुद्धत्वात्। अथ च असत्स्वीकृतौ तथात्वे कल्पिते अपि सा अयुक्ता अन्यकोटिः तदलम्बनस्य ज्याकात्वेन सिद्धा न भवति। तत्रोक्तं वर्तते यो हि प्रदेशो रविमण्डलस्य स्थितः कुगर्भक्षितिजे कथञ्चित् न दृश्यते पृष्ठगदृष्टिसूत्र वशात् पृष्ठोर्ध्वगतैस्तु दृश्यः संदर्शनादेव कृतं दृगुत्थं योग्यं न चादर्शनतश्च तस्य। अयि भो छात्राः, अस्य श्लोकस्य अर्थः वर्तते यो हि रविमण्डलस्य प्रदेशो कुगर्भक्षितिजे स्थितः सः पृष्ठग दृष्टिसूत्रवशात् कथञ्चित् न दृश्यते। पृष्ठोर्ध्वगतैः तु दृश्यः यतः दृगुत्थं संदर्शनादेव कृत तस्य रवेः अदर्शनतः कारणात् च
न च योग्यः नाम तद गर्भलंबन साधनम योग्यनेति। भाष्यकारेण तत्र किमुक्तं, भूगर्भक्षितिजं रविमण्डलस्य यः प्रदेशः स्थितः सः पृष्ठगदृष्टिसूत्रवशात् कथञ्चित् दृश्यते, किन्तु पृष्ठोर्ध्व कथञ्चित् न दृश्यते किन्तु पृष्ठोर्ध्वगतैः जनैः दृश्यो भवति। तत्र गर्भक्षितिजस्थ रविबिंब प्रदेशात् भूबिंब स्पर्शरेखा ऊर्ध्वार्ध सूत्रे यत्र लग्ना तत्र वर्तमानो जनो गर्भस्थ रविबिंब प्रदेशं पश्यति। तेन पृष्ठस्थानस्थं जनसाधनोचितं गर्भक्षितिजलंबनं न अपितु पृष्ठक्षितिजलंबनमेव साधनयोग्यं भवति। यतः संदर्शनादेव सर्गोत्थं दृगसूत्रोत्पन्नं लंबनं कृतं। तस्य गर्भक्षितिजस्य रविबिंब प्रदेशस्य पृष्ठजनेन अदर्शनतः कारणात् तद गर्भलंबनस्य साधनं योग्यं न इति। तद अन्यदपि आह कुगर्भभुजेऽपि गतस्य भानोः संदर्शनं बिम्बमहत्त्वतोऽस्ति, पृष्ठे तु तेनोदितदूषणं न तन्नेति केचित् प्रवदन्ति तन्न कुगर्भसक्तार्कबिम्बदेशात् तद्देशज दर्शनाच्च। अर्थात बिंब महत्वतः कुगर्भभुजेऽपि नाम गर्भक्षितिजे गतस्य अपि भानोः संदर्शनम् अस्ति। तत्र तु पृष्ठे तेनोदित दूषणं न इति केचित् वदन्ति। कुगर्भ सक्तार्कज बिंब देशाद अर्थात भूगर्भ क्षितिज निष्ठः रवि बिंब केंद्रावसरे तन्न विभिन्न देशज दर्शनात् च तन्न सत्। तत्र भाष्यकारेण प्रतिपादितं यत् भूगर्भ क्षितिजे रविमण्डलस्य यः प्रदेशः स्थितः सः पृष्ठगत दृष्टिवशात् कथञ्चित् दृश्यते। तत्र भूगर्भ क्षितिजे अपि गतस्य भानोः बिम्बमहत्त्वतः कारणात् पृष्ठे पृष्ठक्षितिजे स्थितस्य द्रष्टुः संदर्शनं भवत्यतः पूर्वोक्तदूषणं तत्र न संलग्नमिति केचित् वदन्ति। वस्तुतस्तु समीचीनं यतो हि गर्भक्षितिजगते रविबिंब केंद्रात् भूगोलस्पर्शरेखा ऊर्ध्वाधरे यत्र लग्ना तदबिन्दोः पृष्ठोर्ध्वगतत्वात् पृष्ठस्थ जनेन गर्भस्थ रविबिंब केंद्रस्य प्रदेशो न दृश्यते, किन्तु भूव्यासार्धात् रविबिंब व्यासार्धस्य अधिकत्वात् पृष्ठस्थ जनेन गर्भक्षितिज सक्त सूर्यबिंब केंद्रावसरे तदूर्ध्व प्रदेशो दृश्यते। तत्र उपरोक्त श्लोकैः पद्यैः प्रतिपादित लंबनस्य पुनः अशुद्धिमाह। इदानीं तत्र गर्भभुज स्थितादर्काद्यैः सूत्रे गर्भपृष्ठगे तदंतरं विधोर्गोले तन्मते लंबनं यतः अत्र तज्ज्यात्वधस्थास्ति सा तदूर्ध्वगता यतः प्रत्यक्षतस्तदल्पा च कथं मूढैरिहादृतः। अयि भो छात्राः, अस्य श्लोकस्य अर्थः भवति यद् गर्भभुजस्थितात् नाम गर्भक्षितिजस्थितात् अर्कात् सूर्यात् ये गर्भपृष्ठे सूत्रे स्तः विधोर्गोले चंद्रकक्षायां तदंतरं तन्मते लंबनं तद ज्यातु अधस्था तन्मते तदूर्ध्वगता नाम चंद्रकक्षोर्ध्व स्पर्शरूपिणी अस्ति। अतः सा प्रत्यक्षतः अल्पा च तदा कथं मूढैः मूर्खैः अदृता स्वीकृता। भाष्यकारेण तत्र किं मतं स्वकीय स्थापितं तन्मते भास्कर मुनीश्वरयोर्मते गर्भकुजस्थ रविकेन्द्रगत गर्भपृष्ठसूत्रयोः चंद्रकक्षायां यदंतरं तद्दृगलंबनं तल्लंबनस्य ज्या अधस्था भवितुं युक्ता जीवायाः चापान्तरगतत्वाद्, परन्तु तन्मते सा दिगलंबनज्या यतः तदूर्ध्वगता चंद्रकक्षोर्ध्वगता स्पर्शरूपिणी वर्तते। अतः सा प्रत्यक्षतः तदवास्तविक लंबनज्यातो अल्पा। तत्र गर्भपृष्ठसूत्रयोः रविकक्षाभिमुखम् उत्तरोत्तरं संकुचितत्वात्
अतः तादृशी दृगलंबनज्या मूढ़ैः मुनीश्वरैः कथमा कृता स्वीकृता वस्तुतः न सा युक्तेति। भास्कराचार्य मतोपरि साक्षेप तत्र कथं कृतं तदत्र इदानीम् उपस्थाप्यते। दृगलंबनं यद् भवति तत्र दृगलंबने मुनीश्वर प्रतिपादित भास्कराचार्य प्रतिपादित साक्षेप इदानीं भवतां पुरतः। तद्दृगलंबनं तु परमं घटिका चतुष्कं तत्र तस्य किं प्रमाणं भवति श्लोकेऽस्मिन् प्रतिपादितं वर्तते। दृगलंबनं तु परमं घटिका चतुष्कं ज्ञातं मया अनुपतनादिति गर्ववृद्धः यो नैव वेत्ति निपुणं गणितं सगोलं तस्यात्र तंत्र करणव्यसनं वृथैव। अयि भो छात्राः, घटिका चतुष्कं परमं दृगलंबनं तु मया अनुपातत्वात् ज्ञातम् इति उक्तम्। यो गर्ववृद्धः सगोलं निपुणं गणितं नैव वेत्ति तस्य तन्त्रकरणव्यसनम् अत्र वृथा एव भवति। अथात्र तावद् भास्करमते कथं परमदृगलंबनं घटिका चतुष्टकं भवति तदत्र इदानीम् उपस्थाप्यते। तत्र गत्यन्तरस्य तिथ्यंशः परमलंबनलिप्तिकाः इति युक्त्या ग क इति पंचदशभिर्विभज्य प ल क इति लभ्यते। ततो घट्यर्थम अनुपातः यथा तत्र प ल क गुणित षष्टि अनयोर गुणनफलं ग क इत्यनेन विभज्य मानं प्राप्यते। घटिका चतुष्टयं तदेव मानं परमलंबन घटी इति उच्यते। इदानीं पूर्वानयनस्य सयुक्त्या अनुपपन्नतां प्रकटयामि। तत्रोक्तं वर्तते यद भूमिपृष्ठक्षितिजस्थितेर्के दिग्गर्भसूत्रान्तरमिन्दुगोले ततः कुगर्भक्षितिजार्कसिद्धः तत्सूत्रयोरन्तररल्पकं हि तदत्र पूर्वैः परमं प्रकल्प्य ततोनुपातात् कृतमिष्टकाले तत्स्यात् ततोप्यल्पतरं हि तस्माद् भूपृष्ठचिह्ने तु तदुक्तरीत्या कृतं च तन्न्यूनतरं हि दृष्टि तुल्ये तु वृत्ते सुतरां तदल्पं प्रसिद्ध सिद्धे प्रत्यक्ष सिद्धे त्वधिके कथं तन् मध्यस्थ बुद्ध्या सुधिया विचार्यम्। अयि भो छात्राः, अस्य श्लोकस्य अर्थः भूमि पृष्ठ क्षितिज स्थिते अर्के सति इंदुगोले चंद्रकक्षायां यद दृग्गर्भसूत्रान्तरं वर्तते ततः कुगर्भ क्षितिजार्क नाम भूगर्भ क्षितिजस्थ सूर्यस्य सूत्रयोः अन्तरं तद्धि अल्पं सिद्धम्। अत्र पूर्वैः तद परमं प्रकल्प्य ततो अनुपातात् इष्टकाले कृतं तद्धि ततोपि अल्पतरं स्यात् तस्मात् तदुक्तरीत्या तु भूपृष्ठचिह्ने च यत् कृतं तन्न्यूनतरं दृष्टितुल्ये वृते तु सुतरां तदल्पं हि प्रत्यक्ष सिद्धे तु कथम अधिकं स्यात् तद मध्यस्थ बुद्ध्या दिया विद्वद्भिः विचारमिति। अत्र का उपपत्तिः वर्तते अस्य तत्र कप्री इति पृष्ठक्षितिजं वर्तते प्रदर्शितेऽस्मिन् चित्रे। अनेन चित्रमाध्यमेन वयं ज्ञातुं शक्नुमः तत् कप्री इति पृष्ठक्षितिजं वर्तते। ग के इति गर्भक्षितिजं, के क प्री इति त्रिभुजे ज्या कोण के कप्री इत्यस्य मानं प्री के गुणित त्रिज्या अनयोर गुणनफलं क के इत्यनेन विभज्य तत्र तथा च के ग प्री इति त्रिभुजे वर्तते। ज्या कोण के ग प्री इति मान इत्यस्य मानं प्री के गुणित त्रिज्या अनयोर गुणनफलं ग प्री इत्यनेन विभज्य भवति। अत्र के क के इत्यस्य मानं ग के तथा च ग के इत्यस्य मानं ग प्री इत्यस्मात् अल्पं भवति। क के इत्यस्य मानं ग प्री इत्यस्मात् अल्पं भवति। अतः प्री के गुणित त्रिज्या अनयोर गुणनफलं क इत्यनेन विभज्य यन्मानं प्राप्यते। द्वितीय स्थाने प्री के गुणित त्रिज्या अनयोर गुणनफलं ग प्री इत्यनेन विभज्य अनयोर मध्ये द्वितीयं यद् वर्तते तस्य मानम् अल्पं भवति। वा क्षेत्रमित्यापि क्षेत्रोपरि क्षेत्रसंस्थापने कृते सत्सिद्ध्यति। यदा कोण के ग प्री इत्यस्य मानम् अत्र अल्पं भवति कोणात् के क प्री इत्यस्मात्।
तथा क बिंदो कोणके गप्री इत्यस्य मानं कोणके कर कोणकार्यः के च के र रेखे च विधेये अथ च के ग च तथा के कर त्रिभुजयोः क्रमेण एवं प्रकारेण तत्र उपस्थापितं विद्यते। तत्र ज्या कोण ग च के इत्यस्य मानं ज्या कोण के ग च गुणित के ग अनयोर गुणनफलं के च इत्यनेन विभज्य प्राप्यते। तत्र ज्या कोण क र के इत्यस्य मानं ज्या कोण के क र गुणित के क अनयोर गुणनफलं के र इत्यनेन विभज्य प्राप्यते। अतः के ग भवति के क तथा च अतः के र इत्यस्य मानं के च इति तुल्य भवति। ज्या कोण ग च के इत्यस्य मानं ज्या कोण क र के इत्यस्य तुल्यं भवति तथा अतः ग के च इत्यस्य मानं कोण क के र इत्यस्य कोणस्वरूपं भवति। अर्थात् त च इति न र भवति, परन्तु न र इत्यस्य मानं न य इत्यस्मात् अल्पं भवति, त च इत्यस्य मानं न य इत्यस्मात् अल्पं भवति। अतः सिद्धं गर्भक्षितिजात् पृष्ठक्षितिजस्थं लम्बनम् अधिकं, परन्तु पूर्वैः गर्भक्षितिजस्थमेव परमं मत्वा तद् इष्टकाले साधितमेव सति तन्मतेन पृष्ठक्षितिजे गर्भक्षितिजात् अल्पं लम्बनम् आगमिष्यति। वस्तुतः गर्भक्षितिजलम्बनं न्यूनं पृष्ठक्षितिजलम्बनात्, परन्तु अत्र ग ल इत्यस्य मानं प ल इत्यस्मात् मानात् अल्पं भवति इति सिद्ध्यति। तेन तन्मतम् अतीव शुद्धं प्रतिभाति। एवं प्रकारेण एतदपि पुनराह भवति तद्दृक्तुल्ये परमं त्यक्त्वा तदगर्भे स्वीकृतं तु यद् ततोनुपाततश्चेष्ट कालजं तन्न सत्कृतं। तत्र भाष्यकारेण उक्तं यैः भास्कराचार्यैः दृक्तुल्ये दृष्टिस्थानगत गर्भ क्षितिज समानांतरम भूतल छिन्न रविगोल प्रदेश सिद्धवृत्ते वस्तुतः सिद्धं परमं लंबनं त्यक्त्वा गर्भे गर्भक्षितिजे परमं भवति। दृग पृष्ठक्षितिजापेक्षया स्वल्पमपि गर्भकुजोत्थलंबनं परमं स्वीकृतं तत् तद् इष्टकालजं लंबनम् अनुपाततः त्रैराशिकानुपातेन साधितं तदसन्नैव। अर्थात् गर्भकुजोत्थमल्पतरमेव परममत्वा तदवशाद् वास्तविकं परमलंबनस्य संभवस्थले तन्मतेनिष्टकाले ततोपि अल्पं सिद्ध्यति। यत्र सर्वाधिकं समुचितं तद् इष्टकालात् अल्पतरं सिद्धम्, अतः तन्मतं न समीचीनम् इति भावः। तत्र उपपत्ति च आचार्यैः प्रतिपादिता वर्तते। तत्र का उपपत्ति वर्तते? तत्रोक्तं यदुक्तं च यदा स्वल्पं पृष्ठजात् गर्भलम्बनं गर्भपृष्ठजजात्याभ्यां शृणु तत्र सुवासनां कर्णदृक्सूत्रके भानोः कर्णकोटिकर्णौ तु गर्भजौ पृष्ठजे कर्णकोटिस्थः कुखण्डं तु तयोर्भुजः। कोटिकर्णैक्ययोस्तत्र युतिः स्याच्च यथा यथा गर्भस्थभुजकोट्यैक्य पृष्ठश्रुतिभुजैक्ययोः। युतिः कुकेन्द्रजा तद्वज्जात्ययोः संयुतिर्भुवि कार्या समीकृतायां च दिक्चिह्ने क्षिति पृष्ठगे गर्भजं पृष्ठजान्यून मित्थं प्रत्यक्षतः स्फुटं दृग्गर्भसूत्रयोर्मध्ये तज्जात्यद्वयं दर्शनात्। एवं प्रकारेण तत्र भाष्यकारेण अस्य किं मतम् उपस्थापितं? तत्र पृष्ठजात् गर्भालम्बनं च यदुक्तं मुनीश्वरैः तद् सदा स्वल्पं। तत्र गर्भपृष्ठज जात्याभ्यां गर्भपृष्ठोत्पन्न समकोण त्रिभुजाभ्यां सुवासनां शृणु। अत्र पूर्वक्षेत्रे के कप्री इति पूर्वत्रिभुजं के कप्री इति अपरत्रिभुजं भवति। अनयोः यथैकस्य कोटिकर्णयोगबिन्दौ अन्यस्य कोटिकर्णयोगः तिष्ठेत् तत्र च कर्णोपरि कर्ण एवं तथा च के बिन्दौ एव एकस्य भुजकोटियुतौ तदन्यस्य भुजकोटियुतिः स्थापयित्वा पृष्ठजात् गर्भजं गर्भोत्पन्नं लम्बनं न्यूनमिति प्रत्यक्षतः स्पष्टमेवास्ति। अयि भो छात्राः मित्राणि च अस्मिन् प्रसंगे अन्यः यः श्लोकः प्राप्यते अत्रैव ते क्षेत्रजसत्प्रकारे दिग्लम्बनस्यानयनं यदिष्टं
कुपृष्ठदृक् चिह्न वशाद योग्यम विचारणानर्हमपि शृणुत्वम दुःकोटिजो श्रवणक्षितौ तु साध्यो अवलंबनश्च तथा कुखंडे लंबेन्दुकर्णान्तरयोगघातात् पदेन हीनं तु बृहत् कुखंडम तत्कोटिनिघ्निं श्रवणेन भक्तं कलीकृतं चापमतः प्रसाध्यं दृगलंबनं तत्क्षितिगर्भभुजे तत्स्वीकृतक्षेत्रत एव चोक्तं सदोदयास्तक्षितिजा दधस्तादयोग्यदृक्सूत्रवशात् कृतं यत् तन्नोपयुक्तं ग्रहणप्रजातं तथापि चोक्तं क्षितिजोर्ध्वदेशे दृष्टग्रहज्ञानमिहास्ततस्या हीनं यतः स्यात् तदतोऽस्ति युक्तं ग्रस्तोदयास्ते त्वत एव पूर्वैर्न स्वीकृतं तस्य फलं कुजाधः। एवं प्रकारेण तत्र अस्य अर्थः श्लोकस्य अत्र यदि कुपृष्ठदृगचिह्नवशात् अयोग्यं विचारणार्हमपि दृगलंबनस्य आनयनम् एवं इष्टं तदा ते क्षेत्रज सत्प्रकारैः त्वं शृणु। श्रवणक्षितौ कर्णरेखोपरि द्वयोः कोटियोगात् तु अवलम्बः तथा च कुखंडे भूखंडे नाम आवाधे साध्यः। तत्र लंब इंदुकर्णांतर योग घातात् नाम लंब चंद्रकर्णयोः अंतरेण लंब चंद्रकर्णयोग गुण्यान् तद गुणनफलस्य पदेन वर्गमूलेन तु बृहत् कुखंडं बृहद् आवाधाहीनं ऋणं कार्यं यल्लब्धं तद् कोटिनिघ्नं लंबनक्षेत्रस्य कोट्या गुण्यं श्रवणेन लंबनक्षेत्रस्य कर्णेन व्यक्तं लब्धफलं कलीकृत्य अतः तस्य चापं प्रसाद्यं तत् क्षितिज गर्भभुजे गर्भीय क्षितिजे दृगलंबनं तत् मुनीश्वर स्वीकृत क्षेत्रतः एव उक्तं भवति यत् अयोग्य दृगसूत्रवशात् सदा उदयास्त क्षितिजात् अधस्तात् कृतं तत् ग्रहण प्रजातं नोपयुक्तं तथापि क्षितिजोर्ध्वदेशे च उक्तम्। अतः इह इष्टग्रह ज्ञानं ग्रहणस्य ज्ञानं तस्याधीनं लंबनस्याधीनम् अस्ति अतः तद् ग्रस्तोदयास्ते तु युक्तम् अस्ति तस्य फलं कुजादः स्यात् अत एव पूर्वैः न स्वीकृतम्। अथ मुनीश्वरं प्रति भट्टो वदति तद् गर्भक्षितिजस्थेरवौ पृष्ठ सूत्र गर्भसूत्रयोः चंद्रकक्षायां यदन्तरं तदेव चेद् तन्मते परमलंबनं तदास्तु तद यावत् युक्त्या युक्त विवेचना तत्र तदपि त्वदानयनेन नायाति तदेव त्वयैव साधितुम् उचितमासीत् यथा मया तत्र उच्यते। एवं प्रकारेण तत्र उपपत्तिपि प्राप्यते। तत्र या उपपत्ति वर्तते तद् आचार्यैः सम्यक्तया उपस्थापिता वर्तते। एवं च तत्र र केति कोटि प्रदर्शित चित्रेस्मिन् प्री केति भूव्यासार्ध तस्यैव भुजः दो कोटि योगात् के बिन्दोः र प्रीति कर्णाधारोपरि के ल इति लम्बः कार्याः अत्र भुजत्रयावगमात् त्रिभुजे भुजयोः योगः तदन्तर गुणो भुवाहृतौ लब्ध्येति प्रकारान्तरेण लब्धावाधादि ज्ञानं स्फुटं भवति। एवं प्रकारेण तत्र र प्रीक्रे इति त्रिभुज साजात्यमपि जातं भवति तत्र तेन त न इत्यस्य मानं के प्री गुणित र न अनयोर्गुणनफलं र के इत्यनेन विभज्य तच्चापं गर्भक्षितिजस्थेरवौ सति दिग्लम्बनं परन्तु पृष्ठक्षितिजात् ऊर्ध्वगतस्यैव दर्शनोचितत्वात् इदानीं तदधोलम्बनम् अयोग्यत्वात् नोपयुक्तम्। अयि भो छात्राः अस्माभिः अस्य पाठस्य अध्ययनं कृतम्। अत्र अथैवं भट्टकृतमुनीश्वरभास्करयोः परमलम्बनस्य खण्डनेन इदमवसीयते यद् गर्भक्षितिजे परमलम्बनस्य मानं पृष्ठक्षितिजात् न्यूनं भवति। मुनीश्वरकृतं परमलम्बनानयनं वास्तविकगर्भक्षितिजस्य लम्बनं जात्योपि अल्पतरं तथा च तल्लम्बनचापस्य स्पर्शरेखा खण्डरूपैव स्यात्। गर्भक्षितिजस्थेरवौ सति तत्स्थानात् भूपृष्ठस्पर्शकारिणौ रेखा यत्र ऊर्ध्वाधररेखायां लगति तत्स्थानादेव रवेः दर्शनात् तत्सूत्र गर्भसूत्रयोः अन्तराले चन्द्रकक्षायां तन्मतेन परमलम्बनं भवतु परं पृष्ठक्षितिजात् तद् सदा अल्पस्वल्पमेव स्यात्। यतो हि मुनीश्वर
मतेन आनीत परमलंबन सकाशाद यदि इष्टकाले इष्टलंबनानयनं क्रियते तदा ततोप्यल्पतरमेव भवति। एवं प्रकारेण अस्य पाठस्य चर्चा अस्माभिः कृता। अनेन लंबनस्वरूपे वा विविधमतानां खण्डनं भवद्भिः श्रुतम् एव इत्येव उक्त्वा विरमामि। नमस्कारः।